सर्वेभ्यो नमो नमः। अहं डॉक्टर रामप्रसाद जांगिड़ः, व्याख्याता, राजकीय शास्त्री संस्कृत महाविद्यालयः कालाडेरा जयपुरतः। अद्यतनकक्षायां भवतां सर्वेषां हार्दिकं स्वागतं करोमि। प्रियांसः छात्राः, अद्य वयं छन्दोविमर्शस्य तृतीय भागे वर्णिक छन्दान्तर्गत अनुष्टुप इंद्रवज्रा छन्दसां विषये अध्ययनं करिष्यामः। अत्र सर्वप्रथमं भवति प्रश्नः यत् किं नाम वर्णिक छन्दः। तर्हि उच्यते अक्षरैः गणना यत्र, अर्थात् यस्मिन् छन्दसि पादस्थ अक्षराणां वर्णानां वा गणना भवति तत् वर्णिक छन्दः उच्यते। अर्थात् यस्मिन् छन्दसि पादस्थ वर्णानां गणना भवति तदेव वर्णिक छन्दः। इदं वृत्तं श्लोकः पद्यम् इत्यपि कथ्यते, यथा अनुष्टुप छन्दः, इंद्रवज्रा छन्दः, उपेन्द्रवज्रा इत्यादयः। वृत्तमपि भवति, तर्हि भवति प्रश्नः वृत्तं कतिविधम्, कति भेदाः भवन्ति वृत्तस्य। तर्हि उच्यते वृत्तस्य सामान्यतया त्रयः भेदाः भवन्ति। समवृत्तं प्रथमः भेदः, अर्धसमवृत्तं द्वितीयः भेदः, विषमवृत्तं तृतीयः भेदः। समवृत्तम् इत्यस्य का परिभाषा इति चेत् उच्यते यस्य पद्यस्य चत्वारोऽपि पादाः समानेन लक्षणेन युक्ताः भवन्ति तत् समवृत्तम्। यथा अनुष्टुप, इंद्रवज्रा, उपेन्द्रवज्रा एतानि छन्दांसि समवृत्सु आगच्छन्ति। अग्रे अस्ति द्वितीयः भेदः अर्धसमवृत्तम्। अर्थात् यस्य छन्दसः प्रथम तृतीय पादयोः समानता भवति, द्वितीय चतुर्थ पादयोः समानता भवति, तत्र अर्धसमवृत्तम्। एवमेव विषमवृत्तं पद्यस्य चतुर्षु पादेषु अपि भिन्नलक्षणता भवति, तत् विषमवृत्तम्। वर्णिक छन्द ज्ञानाय गणानां ज्ञानमपि आवश्यकं भवति। अतः गणविचारः अस्माभिः अत्र क्रियते। वर्णानां समूहो गणः, त्रयाणां वर्णानां समूहो गण इति भवति। छन्दशास्त्रे अष्टसङ्ख्याकाः गणाः भवन्ति, तथा एकः लघुवर्णः, एकः गुरुवर्णः च भवति। गणानां स्वरूपं परिज्ञातुम् एकं सूत्रं विद्यते। सूत्रम् अस्ति ये मा ता रा जय भा न स ल गाः। अनेन सूत्रेण गणानां निर्धारणं कर्तुं शक्नुमः। गणानां निर्धारणाय इदं महत्वपूर्णं सूत्रं वर्तते। यगणः, मा मगणः, ता तगणः, रा रगणः, जगणः, भा भगणः, न नगणः, सगणः, ल लघुः, गाः गुरुः इति।
यगणः यगणस्य स्वरूपं परिज्ञातुं वयं यकारात् आरभ्य परवर्ती वर्णद्वयं स्वीकुर्मः। ये मा ता। यगणः यगणस्य स्वरूपं ये माता। यकारः लघुः, मा गुरुः, ता गुरुः। एवमेव मगणस्य मातारा, मा गुरुः, ता गुरुः, रा गुरुः। अग्रे गणविच्चा चक्रे वयं पश्यामः कथं भवति गणानां निर्धारणम्। एतेन गणसूचकचक्रेण वयं ज्ञातुं शक्नुमः। अत्र लिखितानि सन्ति गणनामानि, वर्णाः, मात्राः। ये यगणः, मा मगणः, ता तगणः, रा रगणः, ज जगणः, भा भगणः, न नगणः, स सगणः, ल लघुः, गाः गुरुः। यगणः वर्णाः आगच्छन्ति यकारात् आरभ्य परवर्ती वर्णद्वयं मा ता। तर्हि यगणस्य स्वरूपं भवति ये माता। एवमेव मा मगणस्य स्वरूपम् अस्ति मातारा। तगणस्य स्वरूपं ताराज। रगणस्य स्वरूपं राज भा। जगणस्य जभान भा। भगणस्य भान स। न नगणस्य न स ल। स सगणस्य स ल गाः। ल लघुः, गाः गुरुः। एवं प्रकारेण वयं गणनिर्धारणं कुर्मः एतेन गणबोधक सूत्रेण। चक्रं दृष्ट्वा बारंबारं वयं गणनिर्धारणं कुर्मः, अभ्यासं कुर्मः। अग्रे वयं पश्यामः अनुष्टुप् छन्द विषये। किं भवति अनुष्टुप् छन्दसः लक्षणम्? यद्यपि भवन्तः जानन्ति यत् लौकिक संस्कृत वाङ्मये सर्वप्रथमम् अनुष्टुप् छन्दसः एव अवतरणं जातम् आसीत्। शास्त्रेषु वर्णनं मिलति यत् महर्षि वाल्मीकिः स्नानादि कार्यं समाप्य आश्रमं प्रति आगमनावसरे मृतं क्रौञ्चपक्षिणं दृष्टवान्। तथा तस्याः पत्न्याः क्रौञ्चपक्षिणः पत्न्याः करुणक्रन्दनं श्रुत्वा स्वहृदये गतशोकम् एव श्लोकत्वेन वर्णितवान्। स एव श्लोकः आदिश्लोकः वर्तते। श्लोकः एवमस्ति: मा निषाद प्रतिष्ठास्त्वम् अगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम्। इमं श्लोकं महर्षि वाल्मीकिः अनुष्टुप् छन्दसि एव रचितवान्। अतः महर्षि वाल्मीकिः आदिकविः इति कथ्यते। तेषां ग्रन्थः रामायणं, यत्र भगवतः रामस्य चरित्रस्य वर्णनम् अस्ति, तत् आदिकाव्यम्। ततः प्रारभ्य, अर्थात रामायणतः प्रारभ्य अनुष्टुप् छन्दसा अनेकानि महाकाव्यानि, खण्डकाव्यानि, गीतिकाव्यानि, नाटकानि च रचितानि सन्ति। अग्रे वयं पश्यामः अनुष्टुप् छन्दसः लक्षणम्। किमस्ति लक्षणं? तर्हि उच्यते: श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं द्विचतुष्पादयोरश्वं सप्तमं दीर्घमन्ययो। अर्थात यस्य छन्दसः प्रत्येकस्मिन् चरणे षष्ठः वर्णः गुरुः
पंचमः वर्णः च लघुः भवति। द्वितीयचतुर्थपादयोः सप्तमः वर्णः लघुः भवति। प्रथमतृतीयपादयोः सप्तमः वर्णः गुरुः भवति। तत् अनुष्टुप् छन्दः। अनुष्टुप् छन्दसः प्रत्येकस्मिन् चरणे अष्टौ वर्णाः भवन्ति। आहत्य 32 वर्णाः अनुष्टुप् छन्दसि भवन्ति। उदाहरणं पश्यामः। अनुष्टुप् छन्दसः सरलम् अस्ति। इदम् उदाहरणं धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। धर्मक्षेत्रे कुरुक्षेत्रे। छन्दसः प्रथमः पादः वर्तते। प्रथमे पादे षष्ठः वर्णः रु इति वर्तते। यद्यपि रु लघुवर्णः अस्ति, परन्तु तस्य अग्रे क्ष इति अस्ति संयुक्ताक्षरः। संयुक्ताक्षरात् पूर्ववर्णः गुरुः भवति, अतः रु गुरुः अस्ति। एवमेव द्वितीय पादे युयुत्सवः में युयुत्सवः इत्यत्र युः युत त व्यञ्जनवर्णः, अतः यु गुरुवर्णः। तृतीय पादे वा षष्ठः वर्णः वर्तते, गुरुवर्णः। चतुर्थे पादे सं सन यकारः वर्तते अग्रे व्यञ्जनवर्णः, अतः स गुरुवर्णः। चतुर्षु अपि पादेषु पंचमः वर्णः लघु वर्तते। यथा प्रथमे पादे कु लघुवर्णः, द्वितीय पादे यु लघुवर्णः, तृतीय पादे ड लघुवर्णः, चतुर्थे पादे त लघुवर्णः। लक्षणानुसारं द्विचतुष्पादयोर्ह्रस्वम्। सप्तमः वर्णः द्वितीये चतुर्थपादयोः ह्रस्वः भवति। द्वितीय पादे स ह्रस्वः अस्ति, चतुर्थे पादे ज ह्रस्वः अस्ति। दीर्घम् अन्ययोः अन्ययोः अर्थात प्रथम तृतीय पादयोः सप्तमः वर्णः गुरुः भवति। तर्हि प्रथमे पादे क्षे गुरुवर्णः, तृतीय पादे च चै गुरुवर्णः। अतः अस्मिन् उदाहरणे अनुष्टुप् छन्दसः लक्षणं घटितम् अस्ति, स्पष्टम् अस्ति। प्रथमे प्रत्येकस्मिन् चरणे षष्ठः वर्णः गुरु अस्ति, पंचमः वर्णः लघु वर्तते। द्विचतुष्पादयोः द्वितीये पादे चतुर्थपादे च सप्तमः वर्णः लघु अस्ति। प्रथमे पादे तृतीय पादे च सप्तमः वर्णः गुरुः अस्ति, अतः अत्र अनुष्टुप् छन्दः वर्तते। एकवारं पुनः अनुष्टुप् छन्दसः लक्षणं वदामः। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं द्विचतुष्पादयोर्ह्रस्वं सप्तमं दीर्घमन्ययो। उदाहरणम् अपि पश्यामः, उदाहरणम् अपि वदामः। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सव मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। अग्रे वयं पश्यामः इन्द्रवज्रा छन्द विषये। किं भवति अस्य छन्दसः लक्षणं? तर्हि उच्यते
शादीन्द्रवज्रायदितौ जगौग शादीन्द्रवज्रायदितौ जगौग। एकादश अक्षराणि भवन्ति इन्द्रवज्रा छन्दसः प्रत्येकस्मिन् चरणे। स्यादिन्द्रवज्रायदितौ जगौग इदम् अस्य छन्दसः लक्षणं वर्तते। अर्थात यस्य छन्दसः प्रत्येकस्मिन् चरणे तौ तगणद्वयं जगौ जश्च गश्च एकः जगणः गुरुश्च पुनः गः गुरुवर्णः तथा पादान्ते यतिः स्यात् तत् इन्द्रवज्रा छन्दः कथ्यते। अस्य उदाहरणं पश्यामः। अभिज्ञानशाकुन्तलम् अभिज्ञानशाकुन्तलतः अस्ति इदम् उदाहरणं। भवन्तः सर्वेपि परिचिताः सन्ति मन्ये। तर्हि उदाहरणं वदामः लक्षणानुसारम्। स्यादिन्द्रवज्रायदितौ जगौग अर्थो हि कन्या परकीय एव तामद्य सम्प्रेष्य परिग्रहीतु जातो ममायं विशद प्रकामं प्रत्यर्पितन्यास इवान्तरात्मा प्रत्यर्पितन्यास इवान्तरात्मा। अस्मिन् उदाहरणे इन्द्रवज्रा छन्दसः लक्षणं घटितम् अस्ति। उदाहरणे प्रत्येकस्मिन् चरणे क्रमशः तगणद्वयम् अ यद्यपि लघुवर्णः वर्तते किन्तु अग्रे रकारः वर्तते। संयुक्ताक्षरात् पूर्ववर्णः गुरुः भवति। अस्मात् कारणात् अकारः गुरुवर्णः। थो गुरुवर्णः। हि लघु क अग्रे न इति अस्ति। तर्हि गुरु या गुरुवर्णः। प लघु र लघु कि गुरु य लघु ए गुरु व यद्यपि लघुवर्णः तथापि आवश्यकतानुसारं पादान्ते गुरुवर्णः अस्माभिः स्वीकृतः। तर्हि पश्यामः अर्थो हि गुरु गुरु लघु ताराज अर्थात तगणः। एवमेव अग्रे ताराज तगणः जय भान जगणः अन्ते गुरुद्वयम्। एवमेव तगणद्वयम् एकः जगणः अन्ते गुरुद्वयं द्वितीये तृतीये चतुर्थे पादे सन्ति। अतः वयं वक्तुं शक्नुमः यत् अस्मिन् उदाहरणे इन्द्रवज्रा छन्दः वर्तते। पुनः एकवारं पश्यामः वदामः छन्दसः लक्षणम् उदाहरणं च। स्यादिन्द्रवज्रायदितौ जगौग अर्थो हि कन्या परकीय एव तामाद्य सम्प्रेष्य परिग्रहीतु जातो ममायं विशद प्रकामं प्रत्यर्पितन्यास इवान्तरात्मा। भवद्भिः ध्यानपूर्वकम् अद्यतनपाठः पठितः। अतः सर्वेषां धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।